श्री महाकालेश्वराय नमः। स्वागतं स्वागतं अभिनंदनम्। अज्ञानान्तरगहनपतितान् आत्मविद्योपदेशैः त्रातुं लोकान् भवदवशिखा तापपापच्यमानान् मुक्त्वा मौनं वटपिटपिनो मूलतो निस्सरन्ति शम्भोर्मूर्तिश्चरति भुवने शंकराचार्य रूपा मेधा गुरुकुल संगस्थाः बालकाः वयम् उद्युताः शंकरस्य कथां धन्यां नटितुं च यथामति तं सन्तः द्रष्टुम् अर्हन्ति सदसद्व्यक्तिहेतवः हेम्नः संलक्ष्यते ह्यग्नौ विशुद्धिश्यामकापि वा सुदेस्मिन् भवतां सर्दयानां पुरतः सर्वज्ञ नामकम् एकं लघुभूतं नाटकं क्रियते। तत्र आदौ शंकराचार्याणां बाल्यावस्थायां ते एकस्मिन् दिने भिक्षार्थं गच्छन्ति। तत्र ब्राह्मण्याः उदारताम् एवं तस्याः निर्धनतां दृष्ट्वा द्रवितमनः लक्ष्मीं प्रार्थयन्ते। तया च प्रार्थनया प्रीता लक्ष्मीः कनकवृष्टिं करोति। भवति भिक्षां देहि भवति भिक्षां देहि भवति भिक्षां देहि अहो कश्चन शब्दः श्रूयते। भवति भिक्षां कः आगतवान् इति पश्यामि। भवति भिक्षां देहि। अहो तेजस्वी खलु अयं वटुः। ये तुभ्यं भैक्ष्यं यच्छन्ति ते कृतिनः सफलाः धन्याः। वयं तु विधिना वञ्चिताः। ते किमपि दातुं न शक्ताः। भवतु पुनः गृहे अन्वेषयामि यदि किमपि स्यात्। कुत्र भवति? अत्र नास्ति। कुत्र भवति? अत्र किमपि स्यात्। अह किन्तु एक एव आमलकः वर्तते। हे मातः, कुतः भवती दुःखिता अस्ति? कस्मात् रोदिषि? विधिना खलु वञ्चिता वयं वितरितुं वटवे न शक्नुमः। अपि भैक्ष्यमकिञ्चन त्वतो धिक्किदं जन्म निरर्थकं गतं। धिक्किदं जन्म निरर्थकं गतम्। हे महालक्ष्मी, मुरभित्कुटुम्बिनी, कमले कमलाक्षवल्लभे, कुतः त्वमेवं कृतवती? उत्तमाम् एनां स्त्रियं किमर्थं नानुगृहीतवती? हे अम्ब, पश्य तस्याः उदारतां। परं धनहीना आत्मानमेव गर्हयति खलु, तां रक्ष। अङ्गं हरेः पुलकभूषणमाश्रयन्ती भृङ्गाङ्गनेव मुकुलाभरणं तमालम् अङ्गीकृताखिलविभूतिरपाङ्गलीला माङ्गल्यदास्तु मम मङ्गलदेवतायाः। विदितं तव वत्सहृद्गतं कृतमेभिर्न पुरा भवे शुभम्। अधुना मदपाङ्गपात्रतां कथमेते महितामवाप्नुयुः। आहा, किन्नु खलु इदं? हे भृगुनन्दिनी कमलालये नमोस्तु। हे दामोदरवल्लभे परमकृपालुः त्वं मम दृष्टिगोचरासि। नमोस्तु नमोस्तु। यद्यपि एभिः पूर्वं
शुभं न कृतं तथापि तया इदानीं मह्यम् एकं वा आमलकम् अर्पितं खलु तर्हि तस्यै तत्फलं देहि। हा किमिदम् आश्चर्यम् अत्यद्भुतं कनकामलकवृष्टिः खलु। हे शङ्कर त्वं शङ्कर इति सार्थकनामासि। त्वं नूनं कैलासवासी शङ्कर एव। त्वां दृष्ट्वा धन्यास्मि। परिपूतं च कुलं मम। ते फलं दत्वा सफला भव। वत्स चिरञ्जीव चिरञ्जीव। अस्माकं छात्राणां कृपया करतलध्वनिना उत्साहं वर्धयन्तु। केरलक्षितिपतेः सुधन्वनः जयोस्तु केरलक्षितिपतेः सुधन्वनः जयोस्तु केरलक्षितिपतेः सुधन्वनः जयोस्तु। भोः मन्त्रिन् अस्माकं राज्ये सर्वं सुचारु प्रवर्तते खलु। आं राजन् सर्वं सुचारु प्रवर्तते। प्रजानां सुभिक्षमस्ति खलु। आं प्रजानां सुभिक्षमस्ति। गवां संरक्षणं भवति खलु। आमां राजन् गवां संरक्षणं भवति एव। वैदिकानां कर्मभङ्गः नास्ति खलु। नास्ति नास्ति वैदिकानां कर्मभङ्गः एव नास्ति। अस्तु। राज्ञः जयोस्तु। भगवन् निवेदयितुमिच्छामि किञ्चित्। निवेदयतु। अस्मद्देशस्य कालटिक्षेत्रे कश्चित् महान् विलक्षणः प्रतिभावान् ब्रह्मचारी ख्यातः वर्तते। एवं वा, तर्हि दर्शनीयः सः बालः। भोः मन्त्रिन् यथाशीघ्रम् आवयोः मेलनार्थं व्यवस्थां कल्पयतु। स्वस्ति। श्रीशङ्करस्य महिमानं श्रुत्वा केरलक्षितिपतिः सुधन्वा तं दिदृक्षुः। शङ्करं स्वप्रासादम् आनेतुं सचिवं शङ्करगृहं प्रति प्राहिणोत्। राज्ञा आज्ञप्तः मन्त्री शङ्करगृहं प्राप्य तं नमति। शङ्करः स्वगृहे विलसति। ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। भोः शङ्कर कुतो वा मन्त्रेषु स्वराः वर्तन्ते किं वा मेषां प्रयोजनं यदि जानाति तर्हि वदतु। आं मित्रमणे वदामि। तदर्थं प्रथमम् एकां कथां वदामि, ततः भवता प्रयोजनम् अवगन्तव्यं। पुरा त्वष्टानामकः इन्द्रेरुशालुः शक्रपराजयेच्छुः आसीत्। तस्मै इन्द्रमारणाय एकः पुत्रः अपेक्षितः आसीत्। तस्मात् सः एकं यागम् अनुष्ठितवान्। तस्मिन् यागे इन्द्रशत्रुर्वर्धस्व इति मन्त्रे पठनीये इन्द्रशत्रुर्वर्धस्व इति पपाठ। हे आदरणीय त्वां नमामि। कः भवान्? अहं तावत् केरलक्षितिपतेः अमात्यः। आगमनकारणम्? अस्माकं राजा तु असदृशः। तेन सदृशो योद्धा न दृश्यते न वा बोद्धा अस्ति। एवं वा? तेन किम्? तेन राज्ञा सदसि पंडिताः सम्मानिताः अनेके। सः भवतां पादरेणुम् अवनं मन्यते। भवता अस्मत्प्रासादः पवित्रीकर्तव्यः इति राज्ञः प्रार्थना। अमात्य नमते भवते श्रेयांसि भवन्तु। परं वयं तावत् एवं वसामः। भैक्षमन्नम् अजिनं परिधानं नियमेन रूक्षमेव निधानं नैजं कर्म अपहाय राज्ञः सम्मुखं कुतः आगच्छामः? तत्र नास्ति किञ्चित् अस्मादृशाम्। आं क्षन्तव्यः अयं जनः। अज्ञातपूर्वा अस्माकम् इयं व्यवस्था। गच्छतु भवान्। भवन्नाथम् असकृत् इत्थं कथयतु। स्वस्ति।
तत्र इन्द्रशत्रुर्वर्धस्व इति वक्तव्ये इन्द्रशत्रुर्वर्धस्व इति मन्त्रं पपाठ। तस्मात् त्वष्टा इन्द्रघातकं पुत्रं कामयमानः इन्द्रघ्नं पुत्रं प्राप। इदं सर्वं जातं कस्मात्? स्वरदोषादेव खलु। तस्मादेव उक्तं दुष्टशब्दस्वरतो वर्णतो वा मिथ्याप्रयुक्तो न तमर्थमाह सवाग्वज्रो यजमानं हिनस्ति यथेन्द्रशत्रुस्वरतोपराधात् इति। लब्धं वा भवताम् उत्तरम्? आं शङ्कर, लब्धं लब्धं। सम्यक्। हा, जयतु जयतु महाराजः, जयतु जयतु। आगच्छतु भवान्, आगच्छतु भवान्। स्वस्ति, दृष्टो वा सः मेधावी बालकः? आं, मया दृष्टः, वन्दितश्च। अस्मदाह्वानं तस्मै निवेदितं खलु? भवदाह्वानं तस्मै निवेदितमेव। किमुक्तं बालकेन? तेन यदुक्तं तदेव अनुवदामि। वयम् एवं वसामः, भैक्षमन्नम् अजिनं परिधानं नियमेन रूक्षमेव निधानं। नैजं कर्मापहाय किमर्थं राज्ञः सम्मुखम् आगच्छामः? तत्र नास्ति किञ्चित् अस्मादृशाम्। आम्, तेन बालकेन युक्तमेव उक्तं। ज्ञानवृद्धः खलु, महान्तः उपसर्पणीयः। भोः मन्त्रिन्, इदम् उपायनं स्वीकृत्य आगच्छतु, तद्गृहमेव गच्छामः। सोपायनहस्तः राजा मन्दिरणं पुरस्कृत्य शङ्करगृहम् आगत्य उपायनं निधाय प्रणमति। शङ्करः ग्रन्थान् वीक्षमाणः स्वगृहे आलिन्दे प्रकाशते। हे शङ्कर, एष अस्माकं राजा आगच्छति। हे राजन्, एष एव मेधावी बालकः शङ्करः। आम्, परमादरणीय विद्वद्वरेण्य, नमांसि भूयांसि। श्रेयांसि भवन्तु, आशिषः सन्तु। स्वागतं ते महाराज, स्वागतं। भवादृशामाशिष धन्योऽहं। भवतु राजन्, भवतु। आस्यन्ताम्। भवन्तः महान्तः अत्र वसन्तीति धन्यं मम राज्यं। स्वीकुर्वन्तु भवन्तः उपायनानि। एतद्हाटकं न हिताय मम, अनुपकारिणे एव देहि। यथा ज्ञापयन्ति भवन्तः। मया विरचितं नाटकत्रयं वीक्ष्यन्ताम्। आम्। उत्तममस्ति राजन्, उत्तमं। रसार्द्रगुणरीतिविशिष्टमस्ति। भवद्भिः दृष्टं नाटकत्रयमिति धन्यम् आत्मानं मन्ये। इदानीम् ईप्सितन्ते वरं वृणीष्व। मत्सदृशम् उत्तमसुतम् अनुगृह्णन्तु भवन्तः। तथास्तु। तदनु शङ्करस्य प्रसादेन राजा सुधन्वा सुयोग्यं पुत्रं लब्ध्वा चिरं राज्यं शशास। कालान्तरे मातुः अनुमत्या नर्मदातीरं गत्वा श्रीगोविन्दभगवत्पादाचार्याणां कृपापात्रीभूताः तुरीयाश्रमं प्रविश्य स्वगुरोः आज्ञया काशीं गत्वा भाष्यादिकं व्यलिखन्। तदा एकस्मिन् दिने नित्यकर्मानुष्ठानाय स्वशिष्यैः सह गङ्गातीरं गताः। तत्र दृष्टः कश्चित् चाण्डालः। तत्र तेन सह कञ्चन तत्त्ववादम् अकुर्वन्। श्रीराम को अभी 2 लोग आने वाले हैं, श्रीराम को ऐड करना है और उसको कृपया करतलध्वनिना पुनः अस्माकं छात्राणां स्वागतं वन्दनं च कुर्वन्तु। अधुना श्रीशङ्कराचार्याणां चाण्डालेन सह कश्चित् तत्त्ववादः वर्तते। तच्छ्रुत्वा अवश्यं सम्यक् भाति। स्वागतं वन्दनम्।
आह अम्बरमध्यमारूढवान् दिनमणिः गच्छामः जाह्नवी तटम् आह्नादिकं विधातुम् कः खलु एषः आयाति अन्त्यजः खलु तत्रापि भीषणैः श्वभिः अनुद्रतः शब्दं कुर्वन् इदैव खलु आगच्छति दूरं गच्छ अपसर अपसर हे स्वामिन् अवश्यं करोमि ते वचनं परं ज्ञातुमिच्छामि एतत् जन्ममृत्युयुक्तेन देहेन दूरं गन्तव्यं वा उत जन्मरहितेन आत्मना दूरं गन्तव्यं वा नस्वरेण देहेन दूरं गन्तव्यं वा आहोस्वित् अनस्वरेण आत्मना दूरं गन्तव्यं वा आद्यन्तकेन देहेन दूरं गन्तव्यं वा अनस्वरेण आत्मना अनादिना आत्मना दूरं गन्तव्यं वा त्वक्चर्म मांस मज्जा रुधिर पूरितेन देहेन दूरं गन्तव्यं वा वाचामगोचरेण अनोरणीयान् महतो महीयान् इति उपनिषद् उद्घोषितेन आत्मना दूरं गन्तव्यं वा अन्नमयात् अन्नमयम् अथवा चैतन्यमेव चैतन्यात् यतिवर दूरीकर्तुं वाञ्छति किं ब्रूहि गच्छ गच्छ इति आश्चर्यम् अनिर्वर्णनीयं यद् भवदीरितं तत् सत्यमेव एतादृशज्ञानयुतः भवान् चाण्डालो वा भवतु द्विजो वा भवतु भवानेव मम गुरुः भवानेव मम गुरुः जाग्रत् स्वप्न सुषुप्तिषु स्फुटतरा या संविदुजृम्भते या ब्रह्मादिविपीलिकान्ततनुषु प्रोता जगत्साक्षिणी सैवाहं न च दृश्यवस्तिति दृढप्रज्ञापि यस्यास्ति चेत् चाण्डालोऽस्तु सतुद्विजोऽस्तु गुरुरित्येषा मनीषा मम आत्मज्ञानी यस्मिन् कुले वा उदितः भवतु सः पूजनीयः जन्मना ब्राह्मणः अपि यः तत्त्वं न जानाति सः चाण्डालवदुपेक्षणीय एव आह कः एषः साक्षात् उमाकान्तः खलु हे रजनीवल्लभ खण्डमण्डन हे पिनाकिन हे गंगाधर वन्दे त्वाम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवर शाखा लेखनीं पत्रमुर्वीं लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानामीश पारन्न याति तदपि तव गुणानामीश पारन्न याति तदपि तव गुणानामीश पारन्न याति। हे शंकर शोधिता तव तपोधन निष्ठा प्रीतोस्मि तव ज्ञानेन विदितवेद शिखार्था भवान् दुर्मतिमतानि निरस्य वैदिकमतस्थापनं युक्त्यभियुक्तं कुरु पंडितानथ विजित्य जगत्यां ख्यापयाद्वयमते परतत्त्वं मोहसन्तमतवासरनाथान् तत्र तत्र विनिवेश्य विनेयान् धर्मस्थापनम् अधर्मनाशनं साधुरक्षणं च कुरु मंगलानि भवन्तु श्रेयांसि भूयांसि भवन्तु। अहो परमकारुणिकः खलु आशुतोषी पार्वती नायकः विरूपाक्षस्य अनुग्रहेण अवैदिकमतान् निरस्य धार्मिकमतस्थापने यत्नवान् भविष्यामि विरूपाक्षस्य विशेषकृपया विजयी भविष्याम्येव। कदाचित् कालान्तरे कुमारिलभट्टं दिदृक्षवः आचार्याः काशीतः तद्देशम् अगच्छन् तत्र च तुषाग्नौ तपन्तं तम् अपश्यन् ततः कुमारिलभट्टस्य प्रार्थनया तस्य शिष्यं मण्डनमिश्रं द्रष्टुं रेवानदीतटस्थं माहिष्मतीनगरं सशिष्याः अगच्छन् तद्गृहं प्राप्य पिहितद्वारं गृहं वीक्ष्य स्वयोगशक्त्या गृहं प्राविशन् तत्र च मण्डनमिश्रेण आहूताः व्यासजैमिनी ऋषयः पूर्वमेव तस्मिन् गृहे भवन्ति। हे मुनिश्रेष्ठ व्यास स्वागतम्
परमकारुणिकाय महर्षये जैमिनये स्वागतं स्वागतम् आस्यताम्। हे नरश्रेष्ठ, किं त्वं जानासि मण्डनमिश्रगृहम्? आमां, यस्मिन् गृहे शुकोऽपि शास्त्रवादं करोति तदेव गृहं मण्डनमिश्रस्य गृहम् इति जानातु। अस्तु, धन्यवादः। किं भोः, अत्रैव शुकाः परस्परं शास्त्रं वदन्ति, किम् इदमेव मण्डनमिश्रगृहं वा? परतो वेदवादाः। अस्तु, कञ्चन पृच्छामः। मुक्ति एव ज्ञानं। किं भोः, इदमेव मण्डनमिश्रगृहं वा? आम्, इदमेव अस्माकम् आचार्याणां निवासस्थानं। तर्हि द्वारम् उद्घाटय। अन्तः श्राद्धकार्यं जायमानमस्ति, कृपया प्रतीक्षां कुर्वन्तु अथवा श्वः आगम्यताम्। अस्तु, धन्यवादः। अधुना शंकराचार्य स्वयोगशक्त्या मण्डनमिश्रगृहं प्राप्नुवन्ति। कुतो मुण्डी? अहगलात् मुण्डी। अरे, पन्थास्ते पृच्छते मया। किमाह पन्थाः? त्वं मुण्डापत्यम् इत्याह। तथैव त्वां सम्बोध्य मुण्डापत्येत्याह। अहो पीता किमुसुरा? नैव नैव, श्वेता एव सुरा, त्वमेव स्मर। अरे, किं त्वं जानासि तद्वर्णम्? अहं वर्णं, भवान् रसं। मत्तः जातः कलञ्जासि विपरीतानि भाषसे। सत्यं, त्वत्तः जातः कलञ्जभुक् विपरीतानेव ब्रवीति। दुर्बुद्धे, दुर्वहां कन्थां वहसि, शिखायज्ञोपवीताभ्यां कस्ते भारो भविष्यति। दुर्दुरूढ, दुर्वहां कन्थां वहामि, शिखायज्ञोपवीताभ्यां श्रुतेः भारो भविष्यति। परिरक्षणे अशक्त्या भार्यां त्यक्त्वा ब्रह्मनिष्ठः इति वदन् शिष्यपुस्तकभारेच्छुः त्वम्। तथैव गुरुशुश्रूषणे असक्तः कर्मनिष्ठः इति वदन् स्त्रीशुश्रूषणरतः त्वम्। दौवारिकान् वञ्चयित्वा स्तेनवत्वमागतः। भिक्षुभ्यः अन्नम् अदत्वा कथं त्वं स्तेनवद्भोक्ष्यसे? क्व ब्रह्म, क्व च त्वं दुर्मेधाः, क्व सन्न्यासः, क्व वा कलिः? स्वाद्वन्नभक्षकामेन त्वया योगिनां वेषः धृतः। क्व स्वर्गः, क्व दुराचारः, क्व अग्निहोत्रं, क्व वा कलिः? स्त्रीकामेन त्वया कर्मिणां वेषः धृतः। हे मण्डन, एवं चर्चां मा कुरु। शङ्करः यतिवरेण्यः अस्ति, तमपि आमन्त्रय। श्राद्धसमये यतिभोजनं श्रेयःप्रदम्। सत्यं सत्यं, व्यासमहर्षेः वचनं परिपालय मण्डन। साक्षात् विष्णुरिव अत्र आगतः शङ्करः। त्वमेव धन्यः, विष्णुस्थाने तं पूजय, श्रेयो भविष्यति। अस्तु, यथा ज्ञापयन्ति भवन्तः। महतामाज्ञया त्वां भैक्षकृते निमन्त्रये। नाहमन्नं बिभिक्षे, वादभिक्षामेव इच्छामि। अस्तु भोः, जयाजयौ कः निर्णेष्यति? व्यासजैमिनी निर्णेष्यतः। मास्तु मास्तु, एतादृशमहत्कार्यं मण्डनभार्यायो निर्वहतु। सत्यं, सरस्वतीस्वरूपा सा एव निर्वहतु। अस्तु, भवतु तथैव भवतु। इदानीं श्राद्धकार्यं चलतु, श्वः एव वादभिक्षा भवतु। ततः मण्डनपण्डितः सश्रद्धं श्राद्धं करोति। तत्र आचार्याः विष्णुस्थाने नियुक्ताः भिक्षां स्वीकुर्वन्ति। श्राद्धान्ते व्यासजैमिनी अन्तर्हितौ भवतः। आचार्यास्तु सशिष्याः नद्याः तटोद्याने यामिनीं यापयित्वा प्रातःकाले विहितं कर्मानुष्ठाय मण्डनगृहं प्राप्तः। तत्र व्यास आज्ञया उभयभारत्याः आध्यक्षे वादः प्रचलति। शंकराचार्याणां करतलध्वनिना स्वागतं कुर्वन्तु।
हे आर्ये यतिवरेण्यं स्वागतीकुर्मः। भोः यतिवरेण्य स्वागतम् आस्यता। अस्तु। हे ज्ञानस्वरूपिणी सुदतिशारदे समस्तविद्याविशारदे भवती एव श्रुततारतम्यं निर्णयतु। ओं तथैव अङ्गीकरोमि। अस्यां सदसि अयं नियमः यत् यः पराजयभाक् सः इतरस्य आश्रमम् आददीत इति। अत्र कृपया भवतां सम्मतिं सूचयन्तु। यद्यहं वादे पराजयभाक् तर्हि कषायचेलं परिहृत्य शुक्लं वसनं वसीये। यदि मे जयान्यः स्यात् तर्हि सन्न्यासाश्रमं स्वीकुर्याम्। भवतु, इदानीं द्वयोः गले मालां समर्पयामि। यस्य माला मलिनभावमुपैति तस्य विजयेतरः निश्चयः। इदानीं वादः भवतु। स्वमतम् उपस्थापय। अस्तु। वेदान्तानप्रमाणं चितिवपुषि पदे तत्र सङ्गत्य योगात् पूर्वो भागः प्रमाणं पदचयगमिते कार्यवस्तुन्यशेषे शब्दानां कार्यमात्रं प्रति समधिगता शक्तिरभ्युन्नतानां कर्मभ्यो मुक्तिरिष्टा तदिह तनुभृताम् आयुषः स्यात् समाप्तेः। ब्रह्मैकं परमार्थसच्चिदमलं विश्वप्रपञ्चात्मना शुक्तिरूप्यपरात्मनेव बहला ज्ञानावृतं भासते। तज्ज्ञानात् निखिलप्रपञ्चनिलया स्वात्मव्यवस्था परं निर्वाणं जनिमुक्तमभ्युपगतं मानं श्रुतेर्मस्तकम्। भोः यतिक्ष्माधिपते, जीवेशयोः वास्तवम् ऐक्यरूप्यं वयं न प्रतीमः। जीवेशयोः ऐक्यमेव सत्यं, तत्त्वमसि इत्यादि वाक्यमेव प्रमाणम्। तत्त्वमादिवचांसि हुं फट मुखानीव अर्थरहितानि एव। भोः यतिवरेण्य, द्वासुपर्णा सयुजा सखायेत्याद्या श्रुतिः भेदमुदीरयन्ति। जीवेशयोः पिप्पलभोक्तृभोक्त्रोः अभेदश्रुति बाधिका खलु। प्रत्यक्षविफले भेदे परात्मभेदे श्रुति नह नयवित् प्रमाणं स्यात्। अन्यथा मौनमतत्परोऽपि स्वार्थे सर्वः अर्थवादः विद्वन्। योगिन् वृत्तिशरीरे भवतीत्यमुष्मिन्नर्थे हि शारीरपदस्य योगः। तस्मिन् भवन् सर्वगतो महेशः कथं न शारीरपदाभिधेयः। भवच्छरीरादितरत्र च ईशः विभाति, अतस्तः कथं शारीरपदाभिधेयः भवति। नभश्शरीरे भवति तथापि न केऽपि शारीरमितीरयन्ति। अस्तु, यद्येष मन्त्रः अनविधाय जीवप्राज्ञौ वदेत् बुद्धिशरीरभाजौ अत्तीति भोक्तृत्वम् अचेतनायाः बुद्धेः वदेत्, तर्हि कथं वा प्रमाणं स्यात्। अदाहकस्यापि अयसः कृशानोः आश्लेषणात् दाहकता यथा आस्ते तथैव अचेतनायाः बुद्धेरपि चिदनुप्रवेशात् भोक्तृत्वं स्यात्। छायातपौ यद्वद् अतीव भिन्नौ जीवेश्वरौ अपि तथैव भिन्नौ इति ब्रुवाणा काठकश्रुतिः अभेदश्रुतिबाधिका खलु। व्यवहारसिद्धं भेदं वदन्ती सा अभेदपरश्रुतिं न बाधते। एषा तु अपूर्वार्थतया भेदश्रुतेः प्रत्युत बाधिका स्यात्। ब्रह्मसत्यं जगन्मिथ्या जीवो ब्रह्मैव नापरः। हे बुधाग्रयायिन्, श्रुतेः मस्तकमेव मानं, कर्मभ्यः मुक्तिः नैव। भोः, तर्हि कर्मकाण्डस्य का गतिः। कर्मकाण्डं तु चित्तशुद्धये ज्ञानप्राप्तये च उपयोगी। वस्तुतः ज्ञानादेव मुक्तिः। अहो, भवत्माला मलिना सञ्जाता। तर्हि भवान् खलु
पराजयभावमुपैति न सन्तोषं मा अनुभव। यदि भवान् मां जेता तदा एव वस्तुतः जितवान्। अतः मतिमन् मां विजित्य कुरु शिष्यमिमम्। अस्तु, निजपक्षरक्षणपरैः यदि वधूजनः उत इतरः वा मतप्रभेत्ता भवति तर्हि सः अवश्यं जेतव्यः। याज्ञवल्क्यमुनिरपि गार्ग्यासमं वादमकरोत्, अतः अहं सिद्धोऽस्मि। अहमपि सिद्धा। भवतु, इदानीं द्वावपि भिक्षार्थमुच्चलतम्। आश्चर्यम् अनिर्वर्णनीयम्। वादे पराजितः मण्डनमिश्रः श्रीमदाचार्याणां शिष्यत्वं स्वीचिकीर्षुः। तदा उभयभारती वदति, अहम् अस्य पण्डितस्य अर्धवपुः, अतः माम् अपराजित्य कथं भवान् एनं शिष्यं कर्तुम् अर्हति इति उक्त्वा आचार्यान् विवादाय आह्वयति। आचार्याः अपि तद् अङ्गीकृत्य वादं कुर्वन्ति। तदा उभयभारती चिन्तयति, शास्त्रेषु अयं चतुरः नैव जितः भविष्यति, अतिबाल्ये एव कृतसन्न्यासः, अतः कुसुमास्त्रशास्त्रहृदयं न वेत्ति। अहं तद्विषये पृच्छामि, तदा अवश्यं निर्जितः भविष्यति। पुष्पधन्वनः कियत्यः कलाः वदतु भवान्। इति श्रुत्वा श्रीशङ्कराचार्याः स्वमनसि चिन्तयन्ति, यदि वदिष्यामि उत्तरं मम धर्मसंशयः भविता, न वदिष्यामि चेत् अल्पवेदी भविष्यामि, किं करवाणि, भवतु, एवं प्रार्थयामि। हे सुदति, मासमात्रमवधिः काला दीयतां, ताः कलाः पठित्वा उत्तरं दास्ये। भवतु। उभयभारत्याः सकाशात् लब्धकालः अमरूकराजस्य शरीरं प्रविश्य मासाभ्यन्तरे विदितसर्वकलाः भूत्वा तच्छरीरं परित्यज्य स्वशरीरं प्रविश्य मण्डनगृहं प्रति पुनः आगताः। ततः पुनः वादः प्रवृत्तः। ततः उभयभारत्याः प्रश्नानां सम्यक् उत्तरं दत्वा तामपि जितवन्तः। किम् उत्तरं प्राप्तम्? आम्, प्राप्तमेव उत्तरं। पुष्पधन्वनः चतुष्षष्टिकलाः वर्तन्ते। हे यतिप्रवीर, पुरा दुर्वाससः शब्दाहं भूलोके मानुषी भव इति तदवधिः भवज्जयः इति तेनैव निर्धारितः। इदानीं यथा गतम् अहं ब्रह्मलोके जिगमिषुः अस्मि। त्वया यदा चरितं तत् मर्त्यचरित्रविडम्बनमेव। हे परमात्मन्, आवां विजितौ अहं कामं स्वधाम प्रयास्यामि। दुर्गामन्त्रेण बध्नामि त्वां, त्वया न गन्तव्यं। हे देवी, जानामि त्वां धातुः पत्नीं, वाचाम् आद्यां देवताम्। अस्मत्कल्पितेषु स्थानेषु अर्च्यमाना त्वं शारदाख्या, भक्तेभ्यः इष्टान् अर्थान् दिशन्ति ऋष्यशृङ्गादिक्षेत्रेषु आस्व। यतिपुण्डरीक, तव मनः वेद्मि। यदाहं बाला आसं तदा एकः दैवज्ञः गृहम् अभ्ययात्। मम जननी तं श्रमणं पूजयित्वा मम भाव्यं वक्तुम् अन्वयुङ्क्त। तदा क्षणमात्रनिमीलितलोचनः सः अकथयत्,
बाह्यमतैः सनातनमते खण्डिते समग्रे ब्रह्मा मण्डनमिश्रकवीन्द्ररूपेण अवतारं करिष्यति। अच्युतम् अब्धिसुता इव रुद्रम् अद्रिसुता इव अनुरूपं तं भर्तारं प्राप्य तव सुता मुदिता भविष्यति। अथ कुमतैः नष्टम् औपनिषदं मतं साधयितुं मानुषं वपुः उपेत्य शिवः धरां स्वपदैः समलङ्करिष्यति। यतिवेषधरेण तेन वादे विजितः अस्याः भर्ता विसृष्टगेहः तमेव शरणं गमिष्यति इति उक्त्वा सः प्रययौ। तस्य वचांसि यथा तथम् अभवन्। तस्य वाचः कथम् अन्यथा भविष्यन्ति? सुतदारगृहं द्रविणानि विहितं कर्म च विसृज्य भवन्तं शरणं वृणोमि अनुशाधि किं करो मम कृपया। तथास्तु। एवं तां विजित्य मण्डनमिश्रस्य कृतसन्न्यासाः भगवत्पादाः क्रमेण सर्वाणि अवैदिकमतानि खण्डयित्वा चतुर्षु दिक्षु मठाः स्वमतं स्थापिताः अतः चलो चलो। अधुना भवतां सर्वेषां धन्यवादाः। अधुना पात्रपरिचयः। सूत्रधाररूपेण अहमेव शशाङ्क दुबे। धन्यवादः। सर्वादौ अष्टवर्षीय शंकराचार्यरूपेण श्रीराम गांगूर एवं गृहिणीरूपेण विदुषी, लक्ष्मीरूपेण रंगनाथप्रिया, राजा सुधन्वारूपेण नंदकिशोरः, मंत्रीरूपेण शिवम द्विवेदी, सभासद्रूपेण शिवम द्विवेदी, अंगरक्षकरूपेण विजेंद्र त्रिपाठी, अंगरक्षकरूपेण रामाभिषेकः, षोडशवर्षीय शंकराचार्यरूपेण शंकरः, शंकरस्य मित्ररूपेण आशुतोषः, अपरमित्ररूपेण श्रीरामः, ज्येष्ठ शंकराचार्यरूपेण जयप्रकाश शर्मा, पद्मपादरूपेण विजेन्द्रः, तोटकाचार्यरूपेण आशुतोषः, हस्तामलकरूपेण श्रीरामः, चाण्डालरूपेण शिवमिश्रा, पुनः शिवरूपेण शिवमिश्रा, मंडनमिश्ररूपेण नरहरि, उभयभारतीरूपेण सुदक्षिणा, मंडनस्य अतिथिरूपेण व्यासरूपेण शिवम द्विवेदी, अतिथिरूपेण जैमिनिरूपेण शंकरनारायणः, मंडनमिश्रस्य
शिष्यरूपेण रामाभिषेकः, अपरशिष्यरूपेण शङ्करनारायणः, अपरशिष्यरूपेण शिवमद्विवेदी, ग्रामीणरूपेण गुरुश्रीशान्तः। एवञ्च मुख्य अस्माकं नाटकस्य निर्देशकः एवञ्च कथालेखकः अस्माकम् आचार्यः निवेदयामि, मनीष परोह आचार्यः। कृपया ते मञ्चे आगच्छन्ति वा ते? स्वागतं, कर्तलध्वनिना स्वागतम् अस्माकं कथालेखकः निर्देशकश्च। कुत्र कुत्र अस्माकं दोषः जातः, कस्मिन् अंशे किं कर्तव्यं, रात्रौ 12वादनपर्यन्तम् अथवा प्रातः अथवा माध्याह्ने वा भोजनोत्तरं कथञ्चित् अस्माभिः नाटकं साधितं। सर्वेषां पुरतः अस्माकं प्रथमवारमेव संस्कृतं नाटकं वर्तते। अत्र दोषाः अस्माभिः कृताः, तत्र आच्छादयितुं तु न शक्यते, परन्तु धन्यवादः वक्तुम् अवश्यं शक्यते सर्वैः। अतः पुनः प्रयत्नम् अवश्यं क्रियते एव। अतः सर्वेषाम् उत्साहवर्धनेन पुनः प्रायः नाटकं भविष्यति इति मन्ये। धन्यवादः। Shri Gurubhyo Namaha. I thank you all for patiently waiting till the conclusion of the program. So today's function had been an exploration of traditional education and its relevance today. And it has started at 5:15 sharp and gone up to 8:45. Thank you all for your patience and for making today a grand success. I would like to thank every one of the participants. Sri Mani Dravid Shastrigal, one of the most well-respected Shastra scholars of our time. I thank him profusely for his guidance in our Gurukulam activities and for staying with us the whole day, participating in this event. His speech made the event worthwhile. His enunciation of the Shastras as an extension of Vedas, the emphasis of student and holistic growth by being in the Gurukulam and learning from the Acharyas, not mere education and reading, but to adhere to the Sampradayas can happen only in this atmosphere. I would like to thank Sri Devdutt Patil ji, foremost among the scholars of our times. The trust is indebted to his guidance in the Gurukulam and for traveling for this Shastra Sabha and participating in the event. Thank you, sir. His speech provided a lot of insight. We shall nurture his three edicts: fearlessness and holistic knowledge, mentorship more than just being a teacher, and curiosity will kindle more interest, not just as a planned education. I would also like to thank Sri Devanathan Acharya, well known and with a wealth of experience in Shastras. His scholarly views made the panel discussion meaningful for the audience. Okay, his insight into for the public, his inputs for the public in general, not to spread fear about students and about Shastra and Vedanta, importance of being word perfect and understanding the concepts, that is substance over form, was a treat for all to hear and listen. I would like to thank Sri Jayaraman ji, one of our co-trustees, who made it today and helped us make the panel discussion lively. He made valuable inputs in the past for the welfare of our trust and in planning the future course of actions. Sri Shankar Ramanji, I would like to thank him for accepting the invite at a short notice and enriching the panel discussion. Professor Kamakoti
who took the effort to join the meeting in spite of personal difficulties that were there. I would like to thank all the donors for supporting, many of them regularly from inception. Meenakshi Sundaram Mama and Mami for providing the premises, for conducting the Shastra Sabha, and for providing all support. The Ranjini Hall for giving us complete access today. And for the video and audio support, Sri Sridharan and Sri Trinavakarsu for providing all the support, and for the people of the press. Thank you one and all. Thank you very much.